प्रथमजितन्ते स्तोत्रम्। जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज। जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज। देवानां दानवानां च सामान्यमधिदैवतम् सर्वदा चरणद्वन्द्वम् व्रजामि शरणं तव। एकस्त्वमसि लोकस्य स्रष्टा संहारकस्तथा अध्यक्षश्चानुमन्ता च गुणमाया समावृतः। संसारसागरम् घोरम् अनन्तक्लेशभाजनम् त्वामेव शरणम् प्राप्य निस्तरन्ति मनीषिणः। न ते रूपम् न चाकारो नायुधानि न चास्पदम् तथापि पुरुषाकारो भक्तानाम् त्वम् प्रकाशसे। नैव किञ्चित् परोक्षन्ते प्रत्यक्षोऽसि न कस्यचित् नैव किञ्चिदसिद्धन्ते न च सिद्धोऽसि कस्यचित्। कार्याणाम् कारणम् पूर्वम् वचसाम् वाच्यमुत्तमम् योगानाम् परमाम् सिद्धिम् परमम् ते पदम् विदुः। अहम् भीतोऽस्मि देवेश संसारेऽस्मिन् भयावहे पाहि माम् पुण्डरीकाक्ष न जाने शरणम् परम्। कालेष्वपि च सर्वेषु दिक्षु सर्वासु चाच्युत शरीरे च गतौ चापि वर्तते मे महद्भयम्। त्वत्पादकमलादन्यत् न मे जन्मान्तरेष्वपि निमित्तम् कुशलस्यास्ति येन गच्छामि सद्गतिम्। विज्ञानम् यदिदम् प्राप्तम् यदिदम् स्थानमार्जितम् जन्मान्तरेऽपि मे देव मा भूत्तस्य परीक्षयः। दुर्गतावपि जातायाम् त्वद्गतो मे मनोरथः यदि नाशम् न विन्देत तावतास्मि कृती सदा। न कामकलुषम् चित्तम् मम ते पादयोस्थितम् कामये वैष्णवत्वम् तु सर्वजन्मसु केवलम्। इत्येवमनया स्तुत्या स्तुत्वा देवम् दिने दिने किङ्करोऽस्मीति चात्मानम् देवायैवम् निवेदयेत्। सर्वेषु देशकालेषु सर्वावस्थासु चाच्युत किङ्करोऽस्मि ऋषिकेश भूयो भूयोऽस्मि किङ्करः। यच्चापराधम् कृतवान् अज्ञानात् पुरुषोत्तम मद्भक्त इति देवेश तत्सर्वम् क्षन्तुमर्हसि। अहङ्कारार्थकामेषु प्रीतिरद्यैव नश्यतु त्वाम् प्रपन्नस्य मे देव वर्धताम् श्रीमति त्वयि। वाहमत्यन्तदुर्बुद्धिः क्व चात्महितवीक्षणम् यद्धितम् मम देवेश तदाज्ञापय माधव। सोऽहम् ते देवदेवेश नार्चनादौ स्तुतौ न च सामर्थ्यवान् कृपामात्र मनोवृत्तिः प्रसीद मे। उपचारापदेशेन कृतानहरहर्मया अपचारानिमान् सर्वान् क्षमस्व पुरुषोत्तम। उपचारापदेशेन कृतानहरहर्मया अपचारानिमान् सर्वान्
क्षमस्व पुरुषोत्तम। द्वितीय जितन्ते स्तोत्रम्। जितन्ते पुण्डरीकाक्ष पूर्णषाड्गुण्यविग्रह परानन्द परब्रह्मन् नमस्ते परमात्मने। जितन्ते पुण्डरीकाक्ष पूर्णषाड्गुण्यविग्रह परानन्द परब्रह्मन् नमस्ते परमात्मने। नमस्ते पीतवासन नमः कटकधारिणे। नमो नीलालकाबद्ध वेणीसुन्दर विग्रह स्फुरद्वलयकेयूर नूपुराङ्गदभूषणैः शोभनैर्भूषिताकार कल्याणगुणराशये। करुणापूर्णहृदय शङ्खचक्रगदाधर अमृतानन्दपूर्णाभ्याम् लोचनाभ्याम् विलोकय। कृशम् कृतघ्नम् दुष्कर्म कारिणम् पापभाजनम् अपराधसहस्राणाम् आकरम् करुणाकर। कृपया माम् केवलया गृहाण मधुराधिप विषयार्णवमग्नम् माम् उद्धर्तुम् त्वमिहार्हसि। पिता माता सुहृद्बन्धुः भ्राता पुत्रस्त्वमेव हि। विद्याधनम् च काम्यम् च नान्यत् किञ्चित् त्वया विना। यत्र कुत्र कुले वासो येषु केषु भवोऽस्तु मे। तव दास्यैकभोगे स्यात् सदा सर्वत्र मे रतिः। मनसा कर्मणा वाचा शिरसा वा कथञ्चन त्वाम् विना नान्यमुद्दिश्य करिष्ये किञ्चिदप्यहम्। पाहि पाहि जगन्नाथ कृपया भक्तवत्सल। अनाथोऽहमधन्योऽहम् अकृतार्थः कथञ्चन। नृशंसः पापकृत्क्रूरो वञ्चको निष्ठुरः सदा। भवार्णवनिमग्नम् माम् अनन्यकरुणो दधे। करुणापूर्णदृष्टिभ्याम् दीनम् मामवलोकय। त्वदग्रे पतितम् त्यक्तुम् तावकम् नार्हसि प्रभो। मया कृतानि पापानि त्रिविधानि पुनः पुनः। त्वत्पादपङ्कजम् प्राप्तुम् नान्यत्त्वत्करुणाम् विना। साधनानि प्रसिद्धानि यागादीन्यब्जलोचन। त्वदाज्ञया प्रयुक्तानि त्वामुद्दिश्य कृतानि वै। भक्त्यैकलभ्यः पुरुषोत्तमोऽसौ जगत्प्रसूतिस्थितिनाशहेतुः। अकिञ्चनो नन्यगतिः शरण्य गृहाण माम् क्लेशिनमम्बुजाक्ष। धर्मार्थे काममोक्षेषु नेच्छा मम कदाचन। त्वत्पादपङ्कजास्वाद जीवितम् दीयताम् मम। कामये तावकत्वेन परिचर्यानुवर्तनम्। नित्यम् किङ्करभावेन परिगृह्णीष्व माम् विभो। लोकम् वैकुण्ठनामानम् दिव्यम् षाड्गुण्यसंयुतम्। अवैष्णवानामप्राप्यम् गुणत्रयविवर्जितम्। नित्यसिद्धैः समाकीर्णम् त्वन्मयैः पाञ्चकालिकैः। सभाप्रासादसंयुक्तम् वनैश्चोपवनैर्युतम्। वापीकूपतटाकैश्च वृक्षषण्डैः सुमण्डितम्। अप्राकृतम् सुरैर्वन्द्यम्
अयूताकसमप्रभम् प्रकृष्टसत्त्वसम्पन्नम् कदा द्रक्ष्यामि चक्षुषा क्रीडन्तम् रमया सार्धम् लीलाभूमिषु केशवम् मेघश्यामम् विशालाक्षम् कदा द्रक्ष्यामि चक्षुषा उन्नसम् चारुवदनम् बिम्बोष्ठम् शोभिताननम् विशालवक्षसम् श्रीशम् कम्बुग्रीवम् जगद्गुरुम् आजानुबाहुपरिघम् उन्नतांसम् मधुद्विषम् विशालनिम्ननाभिम् तम् आपीनजघनम् हरिम् करभोरुम् श्रियः कान्तम् कदा द्रक्ष्यामि चक्षुषा शङ्खचक्रगदापद्मैः अङ्कितम् पादपङ्कजम् शरच्चन्द्रशताक्रान्त नखराजिविराजितम् सुरासुरैर्वन्द्यमानम् ऋषिभिर्वन्दितम् सदा कदा वा देवमूर्धानम् मामकम् मण्डयिष्यति कदा गम्भीरया वाचा श्रिया युक्तो जगत्पतिः चामरव्यग्रहस्तम् माम् एवम् कुर्विति वक्ष्यति कदाहम् राजराजेन गणनाथेन चोदितः चरेयम् भगवत्पाद परिचर्यानुवृत्तिषु शान्ताय च विशुद्धाय तेजसे परमात्मने नमो भगवते विष्णो वासुदेवामितद्युते नमः सर्वगुणातीत षड्गुणायादिवेधसे सत्यज्ञानानन्तगुण ब्रह्मणे परमात्मने चतुःपञ्चनवव्यूह दशद्वादशमूर्तये नमस्ते वासुदेवाय ब्रह्मणे चतुरात्मने नमोऽनन्ताय विश्वाय विश्वातीताय चक्रिणे नमस्ते पञ्चकालज्ञ पञ्चकालपरायण पञ्चकालैकमनसा त्वमेव गतिरव्ययः परे व्योम्निस्थितम् देवम् निरवद्यम् निरञ्जनम् अप्रमेयम् अजम् विष्णुम् अब्जनाभम् सुरेश्वरम् वागतीतम् परम् शान्तम् शरणम् त्वाम् गतोऽस्म्यहम् वर्यम् द्वन्द्वातिरिक्तम् त्वाम् कौस्तुभोद्भासि वक्षसम् विश्वरूपम् विशालाक्षम् कदा द्रक्ष्यामि चक्षुषा मोक्षम् सालोक्य सारूप्यम् प्रार्थयेन कदाचन इच्छाम्यहम् महाबाहो सायुज्यम् तव सुव्रत सकलावरणातीत किङ्करोऽस्मि तवानघ पुनः पुनः किङ्करोऽस्मि तवाहम् पुरुषोत्तम आसनाद्यनुयागान्तम् अर्चनम् यन्मया कृतम् भोगहीनम् क्रियाहीनम् मन्त्रहीनमभक्तिकम् तत्सर्वम् क्षम्यताम् देव दीनमामात्मसात्कुरु इति स्तोत्रेण देवेशम् स्तुत्वा मधुनिघातिनम् यागावसानसमये देवदेवस्य चक्रिणः नित्यम् किङ्करभावेन स्वात्मानम् विनिवेदयेत् यागावसानसमये देवदेवस्य चक्रिणः नित्यम् किङ्करभावेन स्वात्मानम् विनिवेदयेत्। तृतीयजितन्ते स्तोत्रम्। जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन
नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज विज्ञापनमिदं देव शृणु त्वं पुरुषोत्तम नरनारायणाभ्याम् च श्वेतद्वीपनिवासिभिः नारदाद्यैर्मुनिगणैः सनकाद्यैश्च योगिभिः ब्रह्मेशाद्यैः सुरगणैः पञ्चकालपरायणैः पूज्यसे पुण्डरीकाक्ष दिव्यमन्त्रैर्महर्षिभिः पाषण्डधर्मसङ्कीर्णे भगवद्भक्तिवर्जिते कलौ जातोऽस्मि देवेश सर्वधर्मबहिष्कृते कथं त्वामसमाचारः पापप्रसवभूरहम् अर्चयामि दयासिन्धो पाहि मां शरणागतम् तापत्रयदवाग्नौ मां दह्यमानं सदा विभो त्राहि मां पुण्डरीकाक्ष केवलं कृपया तव जन्म मृत्युजरा व्याधि दुःखसन्तप्तदेहिनम् पालयाशु दृशा देव तव कारुण्यगर्भया इन्द्रियाणि मया जेतुम् अशक्यम् पुरुषोत्तम शरीरं मम देवेश व्याधिभिः परिपीडितम् मनो मे पुण्डरीकाक्ष विषयानेव धावति वाणी मम ऋषिकेश मिथ्यापारुष्यदूषिता एवं साधनहीनोऽहम् किं करिष्यामि केशव रक्ष मां कृपया कृष्ण भवाब्धौ पतितं सदा अपराधशतं चैव सहस्रमयुतं तथा अर्बुदं चाप्यसङ्ख्येयम् करुणाब्धे क्षमस्व मे यच्चापराधं कृतवान् अज्ञानात् पुरुषोत्तम मद्भक्त इति देवेश तत्सर्वं क्षन्तुमर्हसि अज्ञत्वादप्यशक्तत्वाद् आलस्याद्दुष्टभावनात् कृतापराधं कृपणम् क्षन्तुमर्हसि मां विभो अपराधसहस्राणि क्रियन्ते हर्निशं मया तानि सर्वाणि मे देव क्षमस्व मधुसूदन यज्जन्मनः प्रभृतिमोहवशङ्गतेन नानापराधशतमाचरितं मया ते अन्तर्बहिश्च सकलं तव पश्यतो मे क्षन्तुं त्वमर्हसि हरे करुणावशेन कर्मणा मनसा वाचा या चेष्टा मम नित्यशः केशवाराधने सा स्यात् जन्म जन्मान्तरेष्वपि कर्मणा मनसा वाचा या चेष्टा मम नित्यशः केशवाराधने सा स्यात् जन्म जन्मान्तरेष्वपि चतुर्थ जितन्ते स्तोत्रम् जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्ते वासुदेवाय शान्तानन्तचिदात्मने जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्ते वासुदेवाय शान्तानन्तचिदात्मने अध्यक्षाय स्वतन्त्राय निरपेक्षाय शासते अच्युताय विकाराय तेजसां निधये नमः
प्रधानपुरुषेशाय नमस्ते पुरुषोत्तम क्लेशकर्माद्यसंस्पृष्ट पूर्णषाड्गुण्यमूर्तये त्रिभिर्ज्ञानबलैश्वर्य वीर्यशक्त्यन्तरात्मने त्रियुगाय नमस्तेस्तु नमस्ते चतुरात्मने चतुःपञ्चनवव्यूह दशद्वादशमूर्तये अनेकमूर्तये तुभ्यम् अमूर्तायैकमूर्तये नारायण नमस्तेस्तु पुण्डरीकायते क्षण शुभ्रुललाटसुनस सुस्मिताधरपल्लव पीनवृत्तायतभुज श्रीवत्सकृतलक्षण तनुमध्यविशालाक्ष पद्मनाभ नमोऽस्तु ते विलासविक्रमाक्रान्त त्रैलोक्यचरणाम्बुज नमस्ते पीतवसन स्फुरन्मकरकुण्डल स्फुरत्किरीटकेयूर हारकौस्तुभभूषण पञ्चायुध नमस्तेस्तु नमस्ते पाञ्चकालिक पञ्चकालपरैकान्ति योगक्षेम महाप्रभो नित्यज्ञानबलैश्वर्य भोगोपकरणाच्युत नमस्ते ब्रह्मरुद्रादि लोकयात्रा परिच्छद जन्म प्रभृतिदासोऽस्मि शिष्योऽस्मि तनयोऽस्मि ते त्वञ्च स्वामी गुरुर्माता पिता च मम माधव अपि त्वाम् भगवन् ब्रह्मा शर्वशक्रो महर्षयः द्रष्टुम् यष्टुमपि स्तोतुम् न हि स्मर्तुमपीशते तापत्रयमहाग्राह भीषणे भवसागरे मज्जताम् नाथ नौरेषा प्रणतिस्त्वत्पदार्पिता अनाथाय जगन्नाथ शरण्यशरणार्थिने प्रसीद सीदते मह्यम् नमस्ते भक्तवत्सल मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् यदर्चनम् तत्क्षन्तव्यम् प्रपन्नानाम् अपराधसहो ह्यसि अज्ञानाद्यदि वा ज्ञानात् अशुभम् यत्कृतम् मया क्षन्तव्यम् तदशेषेण दास्येन च गृहाण माम् सर्वेषु देशकालेषु सर्वावस्थासु चाच्युत किङ्करोऽस्मि ऋषिकेश भूयो भूयोऽस्मि किङ्करः सर्वेषु देशकालेषु सर्वावस्थासु चाच्युत किङ्करोऽस्मि ऋषिकेश भूयो भूयोऽस्मि किङ्करः पञ्चमजितन्ते स्तोत्रम् जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज नमस्ते वासुदेवाय शान्तानन्तचिदात्मने अजिताय नमस्तुभ्यम् षड्गुण्यनिधये नमः महाविभूतिसंस्थाय नमस्ते पुरुषोत्तम सहस्रशिरसे तुभ्यम् सहस्रचरणाय ते सहस्रबाहवे तुभ्यम् सहस्रनयनाय ते अमूर्ताय नमस्तुभ्यम् एकमूर्ताय ते नमः
अनेकमूर्तये तुभ्यम् अक्षराय च ते नमः व्यापिने वेदवेद्याय नमस्ते परमात्मने चिन्मात्ररूपिणे तुभ्यम् नमस्त्रय्यन्तमूर्तये अनिष्ठाय स्थविष्ठाय महिष्ठाय च ते नमः नेदिष्ठाय यविष्ठाय सर्वान्तर्यामिणे नमः वर्षिष्ठाय जपिष्ठाय कनिष्ठाय च ते नमः पञ्चात्मने नमस्तुभ्यम् सर्वान्तर्यामिणे नमः कल्पनापोढरूपाय सृष्टिस्थित्यन्तहेतवे नमस्ते गुणरूपाय गुणरूपातिवर्तिने व्यस्ताय च समस्ताय समस्तव्यस्तरूपिणे आदिमध्यान्तशून्याय तत्त्वस्थाय नमो नमः प्रणवप्रतिपाद्याय नमः प्रणवरूपिणे लोकयात्राप्रसिद्ध्यर्थम् सृष्टब्रह्मादिरूपिणे नमस्तुभ्यम् नृसिंहादि मूर्तिभेदाय विष्णवे विपाकैः कर्मभिः क्षोभैः अस्पृष्टवपुषे नमः नमो ब्रह्मण्यदेवाय तेजसाम् निधये नमः नित्यसाधारणानेक लोकरक्षापरिच्छिदे सच्चिदानन्दरूपाय वरेण्याय नमो नमः यजमानाय यज्ञाय यष्टव्याय नमो नमः इज्याफलात्मने तुभ्यम् नम इज्यादिशीलिने नमः परमहंसाय नमः सत्त्वगुणाय च स्थिताय परमव्योम्नि भूयो भूयो नमो नमः संसारे विषयावर्त संकुले च महाभये अपारदुस्तरे गाधे पतितम् कर्मभिः स्वकैः अनाथमगतिम् भीरुम् दयया परया हरे मामुत्तरदया सिन्धो सिन्धोरस्मात् सुदुस्तरात् मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् यदर्चनम् तत्सर्वम् क्षम्यताम् देव दीनम् मामात्मसात् कुरु अहम् हितम् न जानामि त्वाम् व्रजाम्येव केवलम् बुद्ध्वैवम् नय गोविन्द मुक्त्युपायेन वर्त्मना त्वमेव वेत्सि श्रेयो मे नेदमेतदितीति च बुद्धियोगम् च मे देहि येन त्वामुपयाम्यहम् त्वमेव वेत्सि श्रेयो मे नेदमेतदितीति च बुद्धियोगम् च मे देहि येन त्वामुपयाम्यहम्। षष्ठजितन्ते स्तोत्रम्। जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्तेऽस्तु ऋषिकेश महापुरुषपूर्वज श्रीमद्वारवतीनाथ वर्धताम् विजयी भवान् दिव्यम् त्वदीयमैश्वर्यम् निर्मर्यादविजृम्भितम् देवी भूषायुधैर्नित्यैः मुक्तैर्मोक्षैकलक्षणैः सत्त्वोत्तरैस्त्वदीयैश्च सङ्गस्थाभिरसस्तव
प्राकार गोपुरवर प्रासादमणिमण्टपाः शालिमुद्गतिलादीनाम् शालाशैलकुलोज्ज्वला रत्नकाञ्चन कौशेय क्षौमक्रमुकशालिकाः शय्यागृहाणि पर्यङ्क वर्यास्थूलासनानि च कनत्कनकभृङ्गार पतद्ग्रहकलाचिकाः छत्रचामरमुख्याश्च सन्तु नित्याः परिच्छदाः अस्तु निस्तुलमव्यग्रम् नित्यमभ्यर्चनम् तव पक्षे पक्षे विजृम्भन्ताम् मासि मासि महोत्सवाः मणिकाञ्चन चित्राणि भूषणान्यम्बराणि च काश्मीरसारकस्तूरी कर्पूराद्यनुलेपनम् कोमलानि च दामानि कौसुमैः सोरभोद्गमैः धूपाः कर्पूरदीपाश्च सन्तु नित्याः परिच्छदाः नृत्यगीतयुतम् वाद्यम् नित्यमत्र विवर्धताम् श्रोत्रेषु नः सुधाधाराः कल्पन्ताम् काहलस्वनाः कन्दमूलफलोदग्रम् काले काले चतुर्विधम् सूपापूपघृतक्षीर शर्करासहितम् हविः घनसारशिरोदग्रम् क्रमुकाष्टदलान्वितम् विमलानि च ताम्बूल दलानि स्वीकुरु प्रभो प्रीतिभीतियुतो भूयात् नित्यम् परिजनस्तव भक्तिमन्तोपभुञ्जन्तु पौरजानपदैः सह धरणीधनरत्नानि वितरन्तु चिरम् तव कैङ्कर्यमखिलम् सर्वे कुर्वन्तु क्षोणिपालकाः प्रेमदिग्धदृशम् स्मेरम् प्रेक्षमाणास्त्वदाननम् महान्तः सन्ततम् सन्तो मङ्गलानि प्रयुञ्जताम् प्रेमदिग्धदृशम् स्मेरम् प्रेक्षमाणास्त्वदाननम् महान्तः सन्ततम् सन्तो मङ्गलानि प्रयुञ्जताम् पापमेवमवन्नित्यम् पालयन् कुशली भवान्।